सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। जर्मनी राष्ट्रे नैपुण्यकर्मकराणाम् अनुवैद्यानां च विषयेषु बहून् अवसरान् आगच्छन्तीति जर्मनी राष्ट्रस्य सह कौन्सिल् जनरल श्रीमती आनट् बेस्लर् उवाच। परिचरणगृहे अपि बहवः अवसराः सन्ति। एतदर्थं जर्मनी भाषा पठनम् आवश्यकमेव। नोर्कावद् प्रवृत्त्युन्मुखसङ्घेन सह चर्चा सन्तोषजनका भवतीति सा न्यवेदयत्। कण्णूर् मण्डले प्रधानराजवीथ्याः मेलेचौवा मार्गे नूतन उपरिमार्गस्य प्रारम्भप्रवर्तनम् आरभत। अतः एव निर्माणात् परं कण्णूर् नगरयात्रा सुकरं भविष्यतीति तज्ञाः वदन्ति च। अधुना गतागतसम्मर्दः अत्यन्तं भीषणरूपेण एव वर्तते। केरळराज्यस्य प्रमुख रथ्याविकास ULCC संघः अस्य प्रधान नियन्ता भवति। किफ्बी वित्तकार्यसंघः एतदर्थं 32 कोटि रूप्यकाणां व्यवस्था अङ्गीकृतवान् च। केशसंवर्धने मुखकान्त्या च शिघ्रुवृक्षपत्राणि अत्यन्तम् उपकुर्वन्तीति पठनं। शिघ्रुवृक्षपत्राणाम् अणुनिरोधकाः मुखस्य वैरूप्याणि चर्मप्रश्नान् च लघूकर्तुम् अत्यन्तसहायकानि वर्तन्ते। धन्यवादः।